पुण्यश्लोको नलो राजा पुण्यश्लोको जनार्दनः पुण्यश्लोका च वैदेही पुण्यश्लोको युधिष्ठिरः अश्वस्थामा बलिर्व्यासो हनुमानश्च विभीषणः कृपः परशुरामश्च सप्तैते चिरजीवनः सप्तेतां संस्मरे नित्यं मार्कण्डेय यथाष्टमं जीवेद्वर्षतं शाकमिद्विवर्जितः कर्कोटकस्य नागस्य दमयन्त्यानलस्य च ऋतुपर्णस्य राजर्षे कीर्तनं कलिनाशनम् प्रह्लाद नारद पराशर पुंडरीक व्यासांबर सुख सौनक भीष्म ताल्यभान रुक्मांगदार्जुन वशिष्ठ विभीषणादीन पुण्यानिमान परम भागवतारि नमामि धर्मो विवर्धते युधिष्ठिर कीर्तनेन पापं प्रणश्यति कीर्तनेन शत्रुर्विनश्य धनंजय कीर्तनेन माद्रीसुतो कथयतां न भवन्ति रोगाः उमा उषा च वैदेही रमा गंगेति पंचकं प्रातरेव पठे नित्यं सौभाग्यं वर्धते सदा सोमनाथे वैद्यनाथो धन्वन्तर्यथाश्विनो पश्चेतान् अस्मरे नित्यं व्याधिस्तस्य न जायते कपिलाकालो अनन्तो वासुकिस्तक्षस्तथा पश्चेतान् अस्मरतो नित्यं विषबाधा न जायते हरं हरिं हरिश्चन्द्रं हनुमन्तं हलायुधं पंचकं वै अस्मरे नित्यं घोरसङ्कटनाशनम् आदित्यस्य उपेन्द्रस्य चक्रपाणिर्महेश्वरः दण्डपाणे प्रतापी सा क्षुत्रे बाधा न बाधते वसुर्वरुणो सोमो च सरस्वती च सागरः पश्येतां संस्मरेत् यस्तुं तृषा तस्य न बाधते सनत कुमार देवर्षि शुक भीष्म प्लवंगमा पंचेतान् अस्मर्तो नित्यं कामस्तस्य न बाधते राम लक्ष्मणो सीता च सुग्रीवो हनुमान कपिः पंचेतान् अस्मर्तो नित्यं महाबाधा प्रमुच्यते विश्वे सम्माधवं ढुण्ढिं दण्डपाणिं च भैरवं वन्दे काशीं गुहां गंगां भवानीं मणिकर्णिकां महर्षि भगवान् व्यासः कृत्वे मां संहिता पुरा श्लोके चतुर्भिर्धर्मात्मा पुत्रमध्यापैक्षिकम् माता पितृसहस्राणि पुत्रदारा शतानि च संसारेष्वनुभूतानि यान्ति यास्यन्ति चापरे हर्षस्थान सहस्राणि भयस्थान शतानि च दिवसे दिवसे मूढमाविशन्ति न पंडितम् ऊर्ध्वबाहुर्विलोमेश न च कश्चित् शृणोति मे धर्मादर्थस्य कामश्च स किमर्थं न सेव्यते न जातु कामान् भयान् न लोभात् धर्म त्यजे जीवितव्यस्यापि हेतो धर्मो नित्यः सुख दुःखे त्वनित्ये जीवो नित्यो हेतुरस्य च त्वनित्यः न जातु कामान् भयान् न लोभात् धर्मं त्यजे जीवितस्यापि हेतो धर्मो नित्यः सुख दुःखे त्वनित्ये जीवो नित्यो हेतुरस्य त्वनित्यः इमां भारत सावित्री प्रातरुत्थाय पठेत् स भारत फलं प्राप्य ब्रह्मादिगच्छति सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जयिन्यां महाकाल ओंकारं मल्लेश्वरम्
केदारं हिमवत्पृष्ठे डाकिन्यां भीमशङ्करं वाराणस्यां च विश्वेशं त्र्यम्बकं गौतमीतटे वैद्यनाथं चिताभूमौ नागेशं दारुकावने सेतुबन्धे च रामेशं भूष्मेशं च शिवालये द्वादशैतानि नामानि प्रातरुत्थाय पठेत् सर्वपापविनिर्मुक्तः सर्वसिद्धिफलो भवेत्। जय जय श्री सीताराम। हरे राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे हरे।